श्री स्कंद पुराणांतर्गत प्रदोष स्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः, सारो यमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोष समये परमेश्वरस्य, कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जननीत्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं, दधत्पद्मजस्तालो निद्रकरो रमा। भगवती गेयप्रयोगान्विता, विष्णुः सान्द्रमृदङ्गवादनपयोर्देवाः समन्तात् स्थिताः। सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्व, विद्याधरां रवराप्सरसां गणश्च। ये नेत्रिलोकनिकलयाः सहभूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव, पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिने जमाने, सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः, प्रतिगृहेर्वयो निधने नन्दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी, तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः, सारो यमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोष समये परमेश्वरस्य, कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जननीत्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं, दधत्पद्मजस्तालो निद्रकरो रमा। भगवती गेयप्रयोगान्विता, विष्णुः सान्द्रमृदङ्गवादनपयोर्देवाः समन्तात् स्थिताः। सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्व, विद्याधरां रवराप्सरसां गणश्च। ये नेत्रिलोकनिकलयाः सहभूतवर्गाः
प्राप्ते प्रदोष समये हर पार्श्व संस्था अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निधने नन्दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोष समये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके कैलासशैलभुवने त्रिजगज्जननीत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपयोर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च ये नेत्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हर पार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निधने नन्दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके कैलासशैलभुवने त्रिजगज्जननीत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं
ददत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपयोर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषशमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च ये नेत्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषशमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निधने नन्दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके कैलासशैलभुवने त्रिजगज्जननी त्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपयोर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषशमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च ये नेत्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषशमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निधने नन्दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारो यमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम्
नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके कैलासशैलभुवने त्रिजगज्जननीत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपयोर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च ये नेत्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निधने नन्दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्।